गुरुभ्यस्तद्गुरुभ्यश्च नमो वाकमधीमहे वृणीमहे च तत्राद्यौ दम्पती जगतां पती। अथ भाष्यं पठामः। तत्र प्रथमं वाक्यम् एवं भवति। प्रमाणतः अर्थप्रतिपत्तौ प्रवृत्तिसामर्थ्यात् अर्थवत् प्रमाणम् इति न्यायभाष्ये प्रथमं वाक्यम्। अस्य अर्थमिदानीं पश्यामः। इदं प्रमाणेत्यादि सूत्रस्य अवतारणं भवति। प्रमाणप्रमेयेत्यादि सूत्रं तावत् विषयप्रयोजनसमर्पकम्। इदं सूत्रं व्याचक्षाणः वात्स्यायनः महर्षिः पक्षिलस्वामी एवम् अभिप्रैति। भगवता महर्षिणा गौतमेन न्यायदर्शनं प्रणीतं। तत्र कः विषयः, किम् अधिकृत्य इदं न्यायदर्शनं प्रवृत्तम् इति चेत् गुरूपदेशेन श्रुतितः तत्त्वम् अवगतम्। औपनिषदं तत्त्वं श्रवणेन ज्ञातं। तस्य तत्त्वज्ञानस्य प्रतिष्ठा तावत् मननात् भवति। निःश्रेयसं प्रति अपवर्गं प्रति साक्षात् उपयोगी भवति तत्त्वज्ञानं। तत्त्वज्ञाने विषयीभूतं यत् प्रमेयं, यच्च तत्साधकं प्रमाणचतुष्टयं, यश्च मननोपयुक्तः साङ्गः न्यायमार्गः, संशयादि निग्रहस्थानान्तः साङ्गः न्यायमार्गः, एतत् त्रितयम् अधिकृत्य न्यायदर्शनं निर्मितम्। एवञ्च प्रमेयं तत्साधकं प्रमाणं साङ्गं न्यायमार्गञ्च अधिकृत्य इदं न्यायदर्शनं प्रणीतम्। सूत्रं तु प्राचीनोक्तलक्षणलक्षितं भवति। प्राचीनैः स्वल्पाक्षरम् असन्दिग्धं सारवत् विश्वतोमुखम् अस्तोभम् अनवद्यञ्च सूत्रं सूत्रविदो विदुः इति सूत्रस्य लक्षणम् अभिहितम्। तत्र अस्तोभम् इत्यस्य अनधिकम् इत्यर्थः। ये अंशाः अर्थतः लब्धुं शक्यन्ते तेषां कण्ठतः प्रदर्शनं सूत्रेण नैव क्रियते। अतः अर्थलभ्यानाम् अंशानां कण्ठतः न प्रदर्शकम् इदं सूत्रम् इति अस्तोभम् इत्यनेन उच्यते। एवं लघूनि सूचितार्थानि स्वल्पाक्षरपदानि च सर्वतः सारभूतानि सूत्राण्याहुः मनीषिणः इत्यपि प्रमाणश्लोकः विद्यते। आभ्यां श्लोकाभ्यां सूत्रं लक्षितम्। आभ्यां सूत्राभ्यां यत् लक्षणम् उक्तं तेन लक्षणेन लक्षितस्य सूत्रसन्दर्भात्मकस्य न्यायदर्शनस्य व्याख्यानं भगवता वात्स्यायनेन क्रियते। अनेन भाष्येण अप्रतिपत्तिः, विप्रतिपत्तिः, अन्यथा प्रतिपत्तिश्च इति एतत् त्रितयमपि निरस्यते। अप्रतिपत्तिः अबोधः, अज्ञाननिरासः भवति। यथावत् अर्थप्रतिपादनेन विप्रतिपत्तेः अन्यथा प्रतिपत्तेः अपि निरासः भवति। विप्रतिपत्तिः नाम संशयः, अन्यथा प्रतिपत्तिः नाम भ्रमः। अतः अज्ञान संशय अन्यथा ज्ञानानां निरासः अनेन भाष्येण कर्तुमिष्टः। तादृशे अस्मिन् न्यायभाष्ये उपक्रमस्थं यत् विषयप्रयोजनसमर्पकं सूत्रं प्रमाणेत्यादि तत् सूत्रम् अवतारयति वात्स्यायनः महर्षिः। प्रमाणतः इत्यारभ्य सर्वमपि वाक्यं कस्याश्चित् जिज्ञासायाः शान्त्यर्थं विरच्यते। इदञ्च वाक्यं प्रमाणतः अर्थप्रतिपत्तौ प्रवृत्तिसामर्थ्यात् अर्थवत् प्रमाणम् इति वाक्यं किमर्थं प्रवृत्तम् इति चेत् अनेन वाक्येन एकस्य आक्षेपविशेषस्य समाधानं विवक्षितमस्ति। कोऽसौ आक्षेपः? अनेन वाक्येन विवक्षितं समाधानञ्च किम् इति इदानीं पश्यामः। आदिमेन सूत्रेण विषयः प्रयोजनञ्च
इति एतद्द्वयं प्रतिपाद्यते इति उक्तं किल, तत्र इयं शङ्का भवितुमर्हति। विषयप्रयोजनयोः प्रतिपादनं नैव शक्यते इति। कुतः? प्रमाणप्रमेयेत्यादयः ये प्रकाराः उक्ताः ते सर्वे असम्भाविताः। कुतः? मानाधीना मेयसिद्धिः इति अस्ति प्रमाणवचनम्। अत्र मानं प्रमाणं पूर्वं, पश्चात् मेयं प्रमेयं निर्दिष्टं सूत्रे। मानाधीना मेयसिद्धिः इति उक्त्यनुसारात्। अत्र यद्यपि एवं प्रष्टुं शक्यते, मानस्य ज्ञानं प्रमेयसिद्धौ न अपेक्षितं। मानसद्भावमात्रेण मेयस्य ज्ञानम् उदेति। चक्षुः इन्द्रियं प्रत्यक्षप्रमाणं, तस्य सद्भावमात्रेण, चक्षुरादि सद्भावमात्रेण अयं वृक्षः, अयं घटः इत्यादि प्रत्यक्षज्ञानम् उदेति। न हि चक्षुषः इन्द्रियस्य ज्ञानमपि अपेक्षितम्। अतः मानस्य ज्ञानापेक्षा कुतः इति चेत् सत्यं, तथापि इदमित्थम् इति मेयतत्त्वज्ञानं मानसाधुत्वज्ञानादेव भवति। यद्यपि मानसद्भावमात्रेण मेयसिद्धिः भवति, प्रमाणस्य ज्ञानं पुनः न अपेक्षितं मेयसिद्धौ, किन्तु मेयतत्त्वज्ञानं प्रति मानस्य प्रमाणस्य साधुत्वज्ञानं कारणम् इति उच्यते। मेयतत्त्वज्ञानं किम्? इदमित्थम् इति ज्ञानम्। इदमित्थम् इति ज्ञानं मानसाधुत्वज्ञाने सत्येव भवति। इदं प्रमाणं साधु, इदं प्रमाणम् असाधु इति विवेकः अपेक्षितः। इदं साधु मानम्, इदम् असाधु वा इति विविच्य साधुमानमूलकत्वात् इदं प्रमेयम् इदं मेयम् इत्थमेव इति लौकिकः अनुभवक्रमः इति। साध्वसाधु मानविवेकेनैव इदं साधुमानमूलकत्वात् इत्थमेव भवति इति निर्धारणं जायते। तथा च प्रमाणगत प्रामाण्यज्ञानं विना प्रमेयतत्त्वज्ञानं नैव सम्भवति। प्रामाण्यं नाम तद्वति तत्प्रकारक ज्ञानरूपाया प्रमा तत्करणत्वं, प्रमाकरणत्वमेव प्रामाण्यम्। इदञ्च ज्ञानगतं यत् तद्वति तत्प्रकारकत्वरूपं प्रमात्वं तद्ग्रहापेक्षं भवति। ज्ञाने प्रमात्मके यत् तद्वति तत्प्रकारकत्वं रूपं प्रमात्वं भवति, तस्य ग्रहणे सति प्रमाणे तद्वति तत्प्रकारकज्ञानकरणत्वरूपं प्रमाणत्वं ग्रहीतुं शक्यते। अस्तु, प्रमात्वं कथं ग्राह्यं? ज्ञानगतं प्रमात्वरूपं प्रामाण्यं कथं ग्राह्यम् इत्यत्र विवादः वर्तते। केचित् इदं प्रामाण्यं स्वतः गृह्यते इति वदन्ति, अन्ये तु इदं परतः गृह्यते इति वदन्ति। स्वतः गृह्यते इति मीमांसकादयः, परतः गृह्यते इति नैयायिकाः। इदानीम् आक्षेपः कः इति चेत्, उभयथापि इदं न सम्भवति। ज्ञाने विद्यमानं यत् प्रमात्वरूपं प्रामाण्यं, तस्य स्वतः अपि ग्रहणं न सम्भवति, परतः अपि ग्रहणं न सम्भवति। कुतः इति चेत्, स्वगतप्रामाण्यं स्वेन गृह्यते इत्यस्य कः अर्थः? स्वस्य स्वेन ग्रहणं भवति। स्वस्य स्वेन ग्रहणं भवति चेत् स्वगतप्रामाण्यस्य स्वेन ग्रहणं भवति इति वक्तुं शक्यते। परन्तु स्वस्य स्वेन ग्रहणं नैव सम्भवति। यत् ज्ञानं प्रमात्मकम् इति उच्यते, तस्य ग्रहणं तेनैव ज्ञानेन यदि भवति, तर्हि तद्गतं प्रमात्वरूपं प्रामाण्यमपि तेनैव ज्ञानेन गृह्यते। ज्ञानं यस्मिन् ज्ञाने विषयः, तस्मिन्नेव ज्ञाने प्रमात्वमपि विषयः। अतः प्रमात्वं
स्वतो ग्राह्यम् इति वक्तुं शक्यते, परन्तु तदेव न सम्भवति। कुतः? स्वस्य स्वकर्मत्व अयोगात्। स्वस्य स्वकर्मत्वं नैव घटते। कुतः? क्रियाकर्मभावः भेदाधिष्ठानः भवति। ययोः भेदः भवति तयोरेव क्रियाकर्मभावः भवति। ओदनस्य पाकक्रियाकर्मत्वं भवति। ओदनापेक्षया पाकक्रियायाः भिन्नत्वात् स्वस्यैव स्वकर्मत्वं न सम्भवति। अतः प्रमात्मकं ज्ञानं स्वेनैव गृह्यते इत्येतत् वक्तुं न शक्यते। यदि ज्ञानमेव स्वेन न गृह्यते तर्हि ज्ञाननिष्ठं प्रमात्मं सुतरां स्वेन न गृह्यते। अतः प्रामाण्यस्य स्वत एव ग्रहणम् इत्येतत् नैव सम्भवति। किञ्च प्रामाण्यं यदि स्वत एव गृह्येत तर्हि अनभ्यासदशायां संशयः यः अनुभवसिद्धः सः न स्यात् इति। अनभ्यासदशा नाम अभ्यासाभावदशा। अभ्यासः नाम आवृत्तिः, ज्ञानसजातीयज्ञानस्य उत्पत्तिः। उदाहरणार्थम् उच्यते, कदाचित् कस्मिंश्चित् जलाशये कश्चित् पुरुषः जलम् अपश्यत्, ततश्च तत्र स्नानपानादिकमपि अकरोत्। परस्मिन् दिने मध्याह्ने दूरात् तत्र जलाशये यत् जलदर्शनं जायते तत् अभ्यासदशापन्नं ज्ञानं। कुतः इति चेत् प्रथमतः यत् पूर्वदिने यत् जलज्ञानं तस्य पुरुषस्य जातं तत् यथार्थं ज्ञानं, तत् प्रमात्मकं ज्ञानम् इति तेन गृहीतं। तस्य ज्ञानस्य प्रामाण्यं गृहीतं। कथं गृहीतं? तेन स्नानपानादिकं कृतम्, अतः तज्ज्ञानं प्रमा इति ग्रहणं तस्य अस्ति। एवं गृहीतप्रामाण्यकं यत् पूर्वज्ञानं तत् सजातीयं भवति इदं परस्मिन् दिवसे जातं जलज्ञानम्। अतः इदं ज्ञानं गृहीतप्रामाण्यकपूर्वज्ञानसजातीयम्, अतः इदम् अभ्यासदशापन्नं ज्ञानं। तस्मिन् ज्ञाने प्रमात्वसंशयः नैव प्रसज्यते। इदं ज्ञानं प्रमा वा न वा इति संशयस्य प्रसक्तिरेव नास्ति। किन्तु अनभ्यासदशापन्ने ज्ञाने प्रामाण्यसंशयः भवितुमर्हति। यत् ज्ञानं प्रथमतः एव जातं, नाम गृहीतप्रामाण्यकं यत् ज्ञानं तत् सजातीयत्व अनुसन्धान अविषयीभूतं ज्ञानं। पूर्वं प्रमात्मकं ज्ञानं यत् मम जातं तत् सजातीयम् इदं ज्ञानम् इति एतादृश अनुसन्धानस्य अविषयीभूतं ज्ञानं यत् प्रथमतः एव जायमानं जलज्ञानं तत् अनभ्यासदशापन्नं ज्ञानम् इति उच्यते। तदुत्तरं तु इदं ज्ञानं प्रमा वा न वा इति संशयः भवति। अयं संशयः न स्यात्। यदि प्रामाण्यं स्वतः एव गृह्येत तर्हि ज्ञानं स्वतः एव गृह्यते, तर्हि ज्ञानगतं प्रामाण्यमपि गृहीतमेव। अतः प्रामाण्यं गृहीतं चेत्, प्रामाण्यं निर्धारितं चेत् तस्य संशयः नैव भवितुम् अर्हति। अतः अनुभवसिद्धः अयं प्रामाण्यसंशयः न स्यात् इति। अतः क्रियाकर्मभावः स्वस्यैव न भवति, स्वस्यैव स्वकर्मत्वं न भवति। अतः प्रामाण्यस्य स्वतोग्राह्यत्वं न भवति। एवम् अनभ्यासदशायां इदं ज्ञानं प्रमा वा न वा इति अनुभवसिद्धः यः संशयः तदनुपपत्यापि प्रामाण्यस्य स्वतोग्राह्यत्वं न सम्भवति इति युक्तिद्वयेन स्वतः प्रामाण्यस्य ग्रहणं न सम्भवति इति उक्तम्। तर्हि परतः प्रामाण्यस्य ग्रहणं भवतु इति चेत् तदपि न सम्भवति। कुतः? प्रमेयतत्त्वज्ञानार्थं प्रमाणगतप्रामाण्यस्य ज्ञानम् अपेक्षितं।
प्रामाण्यञ्च परतः ग्राह्यम् इति उच्यते चेत् अनुमानतः ग्राह्यम् इति वक्तव्यम्। प्रामाण्यम् अनुमानेन गृह्यते। आदौ जलज्ञानं भवति, ततः परं तत्र प्रवर्तते। प्रवृत्तिः यदि सफला तर्हि प्रवृत्तिसाफल्येन ज्ञानस्य प्रवृत्तिहेतुभूतस्य ज्ञानस्य प्रामाण्यम् अनुमिनोति। इदं जलज्ञानं प्रमा सफलप्रवृत्तिजनकत्वात् इति अनुमानेन प्रामाण्यस्य ग्रहणं भवति इति वक्तव्यम्। एवं रीत्या परतः अनुमानतः प्रामाण्यं गृह्यते इति वक्तव्यम्। अत्र अनवस्थादोषः प्रसज्यते। यतः जलज्ञानगतं प्रामाण्यम् अनुमानेन ग्राह्यं, तदनुमानगतं प्रामाण्यं पुनः तद्रीत्या अनुमानान्तरेण ग्राह्यम् इति वक्तव्यम्। एवम् अनवस्था भवति। अनवस्था नाम अप्रामाणिककल्पनायाः विश्रान्त्यभावः। उत्तरोत्तरं निरवधि प्रामाण्यग्रहकल्पना भवति। अतः कस्यापि अनिश्चयः एव भवति। कस्यापि प्रामाण्यस्य निश्चयः न भवति। जलज्ञानगतस्य प्रामाण्यस्यापि निश्चयः न भवति। तद्ग्राहक अनुमानगतप्रामाण्यस्यापि निश्चयः न भवति इत्येवम्। अतः प्रामाण्यस्य स्वतः वा परतः वा ग्रहण असम्भवात् प्रमाणप्रमेयेत्यादिरूपः विषयः एव असिद्धः। अयं विषयविभागः एव, पदार्थविभागः एव असिद्धः इति आक्षेपः। अयञ्च आक्षेपः सौगतानां भवति, बौद्धानाम् आक्षेपः। बौद्धैः सर्वप्रमाणप्रमेयानाम् अपलापः क्रियते। अतः सर्वप्रमाणप्रमेय अपलापि सौगतानाम् अयम् आक्षेपः। अस्य आक्षेपस्य परिहारार्थमेव इदं प्रथमं भाष्यवाक्यं प्रवृत्तम्। परतः प्रामाण्य समर्थनम् अनेन वाक्येन क्रियते। ततश्च उक्तस्य सौगताक्षेपस्य परिहारोऽपि क्रियते। प्रमाणजन्या या अर्थप्रतिपत्तिः तज्जन्यायाः प्रवृत्तेः सामर्थ्यात् साफल्यात् प्रमाणस्य प्रामाण्यम् इति वाक्यस्य अर्थः। अत्र अनुमानप्रयोगः विवक्षितः। प्रमाणम् इति पक्षनिर्देशः। किं साध्यते इति चेत् अर्थवत् प्रमाणम् इत्युक्तं किल। तत्र प्रमाणं पक्षीकृत्य अर्थवत्वं साध्यते। हेतुः कः इति चेत् सफलप्रवृत्तिजनक अर्थप्रतिपत्तिजनकत्वात् इति हेतुः। भाष्ये प्रथमवाक्यात् अनुमानं लभ्यते इति उक्तं। प्रमाणम् अर्थवत् सफलप्रवृत्तिजनक अर्थप्रतिपत्तिजनकत्वात् इति अनुमानं। सफलप्रवृत्तिजनिका या अर्थप्रतिपत्तिः तज्जनकत्वरूपः अयं हेतुः कथं लभ्यते इति चेत् भाष्ये विद्यमानं यत् आदिमं पदत्रयं तेन इदं लभ्यते। प्रमाणतः अर्थप्रतिपत्तौ प्रवृत्तिसामर्थ्यात् इति पदत्रयेण किं बोध्यते? प्रमाणजन्य अर्थप्रतिपत्तिजन्य प्रवृत्तिगतसामर्थ्यं बोध्यते। प्रमाणजन्या या अर्थप्रतिपत्तिः तज्जन्या या प्रवृत्तिः तद्गतं सामर्थ्यं बोध्यते। तुल्यवित्तिवेद्यतया प्रमाणे सफलप्रवृत्तिजनक अर्थप्रतिपत्तिजनकत्वं बोध्यते। अतः अयं हेतुः भाष्यपङ्क्तितः लभ्यते। अर्थवत्वं नाम अर्थ अव्यभिचारित्वम्। इदम् अर्थ अव्यभिचारित्वमेव प्रमाणस्य प्रामाण्यं नाम। यदि रजतबोधकप्रमाणस्य रजतभिन्नमपि विषयः स्यात् तर्हि रजतरूप अर्थसम्बन्धः न स्यात्। तर्हि कथं रजतार्थिप्रवृत्तेः अपेक्षितफलवत्वं स्यात्? अतः प्रमाणम् अर्थवत्
भवति अर्थ अव्यभिचारी भवति इति पंक्त्यर्थः। अस्य भाष्यस्य निगूढाशयस्तावत् आदौ प्रमाणनिरूपणं केन हेतुना कृतं मानाधीना मेयसिद्धिः इत्यतः प्रमाणस्य प्राक् निरूपणं कृतं, किन्तु मेयतत्त्वज्ञानं प्रति मानम् अपेक्षितं, किन्तु मानगतप्रामाण्यज्ञानस्य अपेक्षा नास्ति। मानम् इन्द्रियम् इन्द्रियसन्निकर्षो वा मानस्य इन्द्रियसन्निकर्षादेः प्रवृत्तिमात्रेणैव मेयस्य रजतादेः ज्ञानं जायते। तर्हि प्रामाण्यज्ञानस्य का अपेक्षा इति चेत् सत्यं मेयज्ञाने मानस्य ज्ञानं नापेक्षितं, परन्तु लोके तावत् अन्यस्य अन्यथा भानं दृश्यते। अतः यत् रजतज्ञानं जातं तत्र कदाचित् अप्रामाण्यशङ्का भवितुमर्हति। इदं ज्ञानं प्रमा वा न वा इत्याकारकः अप्रामाण्यसंशयः रजतज्ञाने भवितुमर्हति। यदा रजतज्ञाने अप्रामाण्यशङ्का भवति तदा इदं रजतं वा न वा इति रजतत्वसंशयः जायते। कुतः? बाधकाभावात्, प्रतिबन्धकाभावात्। इदं रजतं वा न वा इति संशयः रजतत्वनिश्चयकाले न भवति। यतः रजतत्वाभावकोटिकसंशयं प्रति इदं रजतं वा न वा इत्याकारकं संशयं प्रति इदं रजतम् इत्याकारकः रजतत्ववत्ता निश्चयः प्रतिबन्धकः, किन्तु सः निश्चयः अप्रामाण्यशङ्का अनास्कन्दितः चेदेव प्रतिबन्धकः भवति। तस्मिन् निश्चये अप्रामाण्यशङ्का यदा न भवति तदा एव सः निश्चयः प्रतिबन्धकः भवति। यदा तु रजतज्ञाने अप्रामाण्यशङ्का उदिता तदा निश्चयात्मकमपि तत् रजतज्ञानम् अप्रामाण्यशङ्कास्कन्दितमेव भवति, न तु अप्रामाण्यशङ्का अनास्कन्दितम्। अतः रजतत्वसंशयं प्रति तज्ज्ञानं प्रतिबन्धकं न भवति। प्रतिबन्धकाभावात् इदं रजतं वा न वा इति रजतत्वसंशयः जायते। इयञ्च अप्रामाण्यशङ्का कदाचित् प्रमाणगतसाधुत्वज्ञानात् निवर्तते। इदं प्रमाणं साधु इति ज्ञानात् अप्रामाण्यशङ्कायाः निवृत्तिः भवति। तथापि तदपेक्षया प्रमागतप्रामाण्यज्ञानं प्रति मुख्यः हेतुः भवति प्रमागतं सफलप्रवृत्तिजनकत्वमेव। यतः अयं हेतुः प्रमागतं यत् सफलप्रवृत्तिजनकत्वं तत् प्रमागत अप्रमात्वसन्देहं निवर्तयति। यतः इदं ज्ञानं सफलप्रवृत्तिजनकम् इति निश्चये सति इदं ज्ञानं प्रमा वा न वा इति संशयः न भवति। यथा अयं हेतुः प्रमागत अप्रमात्वसन्देहं निवर्तयति तथा प्रमाणगत असाधुत्वसन्देहमपि कदाचित् निवर्तयति। इदं प्रमाणं साधु वा न वा इति सन्देहमपि निवर्तयति इत्यभिप्रायेणैव अत्र प्रमाणस्य अर्थवत्वं प्रवृत्तिसामर्थ्याधीनम् इति अभिहितम्। इदं वेदेपि दृश्यते। वेदे द्विविधं वाक्यं वर्तते, दृष्टार्थबोधकम् अदृष्टार्थबोधकञ्च इति। दृष्टार्थबोधकं वाक्यं चित्रया यजेत पशुकामः इत्यादि वाक्यं। चित्रेष्टिः दृष्टफला भवति, पशुरूपफलाय चित्रेष्टिः विधीयते। चित्रेष्टेः पशुरूपं दृष्टं फलम् अस्ति इत्यतः चित्रेष्टिः दृष्टार्था। तद्बोधकम् इदं वाक्यं दृष्टार्थबोधकं वाक्यं। तस्य च वाक्यस्य प्रामाण्यं कथं निश्चीयते इति चेत् अनुमानेन निश्चीयते। कथं? प्रवृत्तिसामर्थ्यात्। यः पुरुषः चित्रेष्टिम् अनुतिष्ठति तस्य पशुरूपं फलं नूनं भवति। अतः चित्रेष्टौ तस्य पुरुषस्य या प्रवृत्तिः सा सफला भवति, समर्था भवति। तदीयप्रवृत्तिसामर्थ्येन हेतुना
चित्रेष्टि विधायकवाक्यस्य प्रामाण्यम् अनुमीयते। चित्रया यजेत पशुकामः इति वाक्यार्थज्ञानस्य प्रमात्वं निश्चीयते। तद्वत् अदृष्टार्थबोधकवाक्यार्थज्ञानेऽपि प्रमात्वं निश्चेतुं शक्यते। यजेत स्वर्गकामः इत्यादि वाक्यम् अदृष्टार्थबोधकं। ज्योतिष्टोमादि यागः स्वर्गरूप अदृष्टफलार्थः। तद्बोधकं वाक्यं प्रमाणं। तज्जन्यस्य वाक्यार्थज्ञानस्य प्रमात्वं निश्चीयते। केन हेतुना? प्रमाणभूतवाक्यजन्यत्वात् इति। यथा प्रमाणभूतवेदवाक्यजन्यत्वात् चित्रेष्टिविधायकवाक्यार्थज्ञानं प्रमा, तथा प्रमाणभूतवाक्यजन्यत्वेन हेतुना अदृष्टार्थबोधकवाक्यार्थज्ञानमपि प्रमा इति निश्चीयते। तस्मात् सफलप्रवृत्तिहेतुत्वरूपेण हेतुना एव प्रामाण्यं सिद्ध्यति। तस्मात् परतः प्रामाण्यं गृह्यते इति। आदौ सौगतैः यः आक्षेपः कृतः, प्रामाण्यं स्वतः अपि ग्रहीतुं न शक्यते, परतोपि ग्रहीतुं न शक्यते इति, तस्य परिहारः कथम् इति चेत्, तस्य परिहारः इत्थं क्रियते। प्रामाण्यं स्वतः गृह्यते चेत् यत् दूषणम् अभिहितं तस्य इदानीं प्रसक्तिरेव नास्ति। कुतः? नैयायिकैः प्रामाण्यस्य स्वतोग्राह्यत्वस्यैव अस्वीकारात्। तर्हि परतः प्रामाण्यस्य ग्रहणस्वीकारात् तत्र अभिहितं दूषणं तदवस्थं किल इति चेत्, तस्य दूषणस्य परिहारः एवं विवक्षितः। परतः प्रामाण्यस्य ग्रहणे अनवस्था अभिहिता। रजतादिज्ञाने प्रमात्वम् अनुमानेन ग्राह्यं। तस्मिंश्च अनुमाने प्रामाण्यम् अन्येन अनुमानेन ग्राह्यं। सफलप्रवृत्तिजनकत्वेन हेतुना अन्येन वा हेतुना प्रामाण्यं ग्राह्यं। तद्गतं प्रामाण्यञ्च अन्येन अनुमानेन ग्राह्यम् इत्येवम् अप्रामाणिककल्पनायाः विश्रान्त्यभावः भवति इति अनवस्था अभिहिता। परन्तु नैयायिकमते इयम् अनवस्था नास्ति। मेयनिश्चयं प्रति मानस्य प्रामाण्यनिश्चयः कारणम् इत्येव न स्वीक्रियते नैयायिकैः। रजतनिश्चयं प्रति प्रमाणगतप्रामाण्यनिश्चयः न कारणम् इति। अतः अनवस्थायाः प्रसक्तिरेव नास्ति। यतः सर्वत्र पुरुषाणां सन्देहः न भवति। प्रवृत्तिसाफल्यात् मनसः सुखानुभवादिः असन्दिग्धः भवति। तस्मात् हेतुज्ञान प्रामाण्यज्ञान परिश्रमं विनापि हेतुज्ञानमात्रेण प्रमात्वनिश्चयः भवति। प्रमात्व अनुमितौ प्रमात्वसाधकस्य हेतोः ज्ञानमेव अपेक्षितं। हेतुज्ञाने पुनः प्रामाण्यज्ञानं नापेक्षितं। यत्र क्वचित् प्रामाण्यस्य सन्देहधारा भवति, सा च किञ्चित् दूरम् अनुवर्तते, तत्रापि अनवस्थायाः प्रसक्तिः नास्ति इति। तस्मात् परतः प्रामाण्यं गृह्यते इति पक्षः सुस्थः इति सिद्धम्। यत्र प्रमाणाभासेन अर्थप्रतिपत्तिः जायते तत्र प्रवृत्तेः सामर्थ्यं न भवति। दुष्टेन्द्रियादिना यत्र अर्थप्रतिपत्तिः जाता तज्जन्या प्रवृत्तिः विफला भवति। अतः तत्र स्थले प्रवृत्तिसामर्थ्यस्य अभावात् प्रमाणतः अर्थप्रतिपत्तौ इत्यत्र प्रमाणतः इति शब्दः भाष्ये प्रयुक्तः। एतावत्पर्यन्तं भाष्यगतस्य प्रथमवाक्यस्य एकेन प्रकारेण आक्षेपसमाधानपरत्वम् अभिहितम्। अनेन प्रथमवाक्येन प्रकारान्तरेणापि आक्षेपसमाधानम् अभिप्रेतम् इति इदानीम् उच्यते। पूर्वपक्षिणा त्वया प्रमाणसामान्यं प्रतिषिध्यते। प्रमाणसामान्यं प्रतिषेधता त्वया त्वद्वाक्यस्य प्रामाण्यम् इष्यते वा न वा
यदि त्वद्वाक्यस्य प्रामाण्यं न इष्यते, प्रमाणसामान्यं प्रतिषेधता त्वया त्वद्वाक्यस्य प्रामाण्यं यदि नेष्यते तर्हि खण्डनार्थाया त्वत्प्रवृत्तिः तस्याः सामर्थ्यं न भवति। अतः त्वद्वाक्यात् प्रमाणभूतात् अर्थप्रतिपत्तिः भवति। अर्थप्रतिपत्तौ सत्यामेव त्वत्प्रवृत्तिः सफला इति त्वत्प्रवृत्तेः साफल्यम् आदाय अर्थ अव्यभिचारित्वं प्रमाणस्य सिद्ध्यति। अतः सर्वथा प्रमाणं निषेद्धुं न शक्यम् इति। यदि अस्य वाक्यस्य त्वद्वाक्यस्य प्रामाण्यम् इष्यते तर्हि प्रमाणसामान्यस्य प्रतिषेधः न सम्भवति इति उक्तं भवति। इदं प्रकारान्तरम्। अथ भाष्यगतस्य प्रथमवाक्यस्य अभिप्रायान्तरं वर्ण्यते। तच्च इत्थम्। अग्निहोत्रादि कर्मतः स्वर्गादिकं फलं भवति। निःश्रेयसं कस्मात् भवति इति चेत् प्रवृत्तिविशेषेण भवति इति उच्यते। संसारः हेयः, आत्मा च जीवात्मा च उपादेयः। हेये संसारे हेयत्वबुद्ध्या, उपादेये जीवात्मनि उपादेयत्वबुद्ध्या च तयोः हेयत्वादि निरन्तर भावना विषयक प्रवृत्तिः जायते। तया प्रवृत्त्या निःश्रेयसं भवति। मनने प्रवृत्तिः भवति, ध्याने प्रवृत्तिः भवति। अतः प्रवृत्तिविशेषेणैव निःश्रेयसम् इति प्रवृत्तिविशेषस्यैव निरूपणीयत्वात् किमर्थं प्रमाणादिनिरूपणं सूत्रकारेण कृतम् इति शङ्का उद्भवति। तस्यां शङ्कायां प्रमाणतः अर्थप्रतिपत्तौ इत्यादि भाष्यं समाधानार्थं प्रवर्तते। प्रवृत्त्यादिकं प्रत्यपि मूलभूतं भवति प्रमाणमेव। अतः प्रथमं प्रमाणमेव निरूपणीयम् इति भाष्यस्य आशयः। अस्यां योजनायाम् अर्थवत् प्रमाणम् इत्यत्र अर्थवत् इत्यस्य प्रयोजनवत् इत्यर्थः। एवं तृतीयेन प्रकारेण भाष्यपङ्क्तेः आशयः वर्णितः। अस्यैव भाष्यवाक्यस्य अभिप्रायान्तरमपि वर्णयितुं शक्यते। सर्वापेक्षया प्रमाणस्य प्रथमनिर्देशः कुतः इति शङ्कायाम् इदं भाष्यम् अवतीर्णम्। तत्त्वज्ञानम् अपेक्षितं। निःश्रेयसप्राप्तये तत्त्वज्ञानम् अपेक्षितम्। अपेक्षितं तत्त्वज्ञानं प्रति साधकतमं भवति प्रमाणम्। अतः साधकतमत्वात् अतिशयितं प्रमाणमेव प्रधानम् इति भाष्येण विवक्षितं समाधानम्। एवञ्च एतावता उपन्यासेन भाष्यगतस्य प्रथमवाक्यस्य चतुर्धा अर्थवर्णनं सावतरणं कृतम्। स्वपदानि च वर्ण्यन्ते भाष्यं भाष्यविदो विदुः इति उक्तरीत्या भगवता भाष्यकारेण स्वीयं वाक्यमेव तत्र तत्र व्याक्रियते। अतः आदिमस्य भाष्यवाक्यस्य अर्थं स्वयमेव भाष्यकारः विशदयति। प्रमाणम् अन्तरेण न अर्थप्रतिपत्तिः, न अर्थप्रतिपत्तिम् अन्तरेण प्रवृत्तिसामर्थ्यम् इति। अत्र व्यतिरेकमुखेन प्रमाणादेः जनकत्वं स्थापितं। प्रमाणमन्तरेण अर्थप्रतिपत्तिः न भवति इति कथनेन अर्थप्रतिपत्तिं प्रति प्रमाणस्य जनकत्वम् उक्तम्। एवम् अर्थप्रतिपत्तिमन्तरेण प्रवृत्तिसामर्थ्यं न भवति इति कथनेन प्रवृत्तिसामर्थ्ये अर्थप्रतिपत्तिः प्रयोजिका अथवा अर्थप्रतिपत्तिः समर्थप्रवृत्तिं प्रति जनकीभूता इति उक्तं भवति। प्रमाणतः इति तसेः जनकत्वं जन्यत्वं वा अर्थः। प्रवृत्तिसामर्थ्यपदस्य व्याख्यानं करोति प्रमाणेन इत्यारभ्य।
प्रमाणेन खलु अयं ज्ञाता अर्थम् उपलभ्य तम् अर्थम् अभीप्सति जिहासति वा तस्य ईप्सा जिहासा प्रयुक्तस्य समीहा प्रवृत्तिः इति उच्यते। सामर्थ्यं पुनः अस्याः फलेन अभिसम्बन्धः इति। अभीप्सति प्रमाणेन ज्ञाता इंद्रियादिना प्रमाणेन ज्ञाता अर्थम् उपलभ्य अर्थं ज्ञात्वा तम् अर्थम् अभीप्सति प्राप्तुम् इच्छति। यदि सः अर्थः सुखं सुखहेतुः वा स्यात्, सुखं विज्ञाय सुखं प्राप्तुम् इच्छति ज्ञाता। सुखहेतुं ज्ञात्वा सुखहेतुं प्राप्तुम् इच्छति। प्रमाणेन सुखं ज्ञायते चेत् सुखे इच्छा जायते। प्रमाणेन सुखहेतुः ज्ञायते चेदपि सुखहेतौ इच्छा जायते। यदि दुःखं जानाति अथवा दुःखहेतुं जानाति तदा जिहासति। ज्वरादिहेतु धातुवैषम्यादिकं बुद्ध्वा सर्वोऽपि जनः ज्वरं परिहर्तुम् इच्छति, किन्तु वीतरागः सर्वमेव संसारं दुःखं मत्वा तं परिहर्तुम् इच्छति। वीतरागस्य या प्रवृत्तिः या च सरागस्य प्रवृत्तिः तयोः किं वैषम्यमिति चेत् वीतरागस्य प्रवृत्तिः अनिष्टनिवारणार्था एव भवति केवलं। सरागस्य तु प्रवृत्तिः इष्टप्राप्त्यर्थापि भवति अनिष्टनिवृत्त्यर्थापि भवति इति तयोः प्रवृत्त्योः वैषम्यम्। भाष्ये ईप्सा जिहासा प्रयुक्तस्य इति वर्तते। प्रयुक्तस्य इत्यस्य प्रेरितस्य इत्यर्थः। ईप्सा जिहासा प्रेरितस्य समीहा प्रवृत्तिः इति। ईप्सा जिहासाभ्यां प्रेरितस्य तदधीनप्रयत्नवतः पुरुषस्य या समीहा वाग्बुद्धिशरीरव्यापारः स एव प्रवृत्तिः इति उच्यते। अग्रे स्वयं सूत्रकारः भगवान् प्रवृत्तिर्वाग्बुद्धिशरीरारम्भः इति वक्ष्यति। आरम्भशब्दस्य द्वन्द्वान्ते श्रूयमाणस्य प्रत्येकम् अभिसम्बन्धः। अतः वागारम्भः बुद्ध्यारम्भः शरीरारम्भश्च प्रवृत्तिशब्दवाच्यः। अत्र बुद्धिशब्देन मनः गृह्यते। बुध्यते अनेन इति व्युत्पत्त्या मनः विवक्षितं बुद्धिशब्देन। एवञ्च वागारम्भः वाग्व्यापारः मनोव्यापारः शरीरव्यापारश्चेति एतत्त्रयमपि प्रवृत्तिशब्देन विवक्षितम्। एतावता प्रवृत्तिशब्दार्थः उक्तः। प्रवृत्तिशब्दार्थम् उक्त्वा सामर्थ्यशब्दार्थमाह। सामर्थ्यं पुनः अस्याः फलेन अभिसम्बन्धः। फलेन अभिसम्बन्धः एव प्रवृत्तेः सामर्थ्यम्। अस्याः इत्यनेन प्रवृत्तिगतम् अर्थवत्वं प्रमाणगत अर्थवत्वापेक्षया भिन्नरूपम् इति सूचितम्। अत्र प्रकरणे प्रवृत्तेरपि अर्थवत्वम् उच्यते, प्रमाणस्यापि अर्थवत्वम् उच्यते। प्रवृत्तेः अर्थवत्वं फलसम्बन्धवत्वं। प्रवृत्तेः फलाभिसम्बन्धः एव प्रवृत्तिगतम् अर्थवत्वम्। अत्र अर्थशब्दः फलवाची। अर्थ्यते अपेक्ष्यते इति अर्थः। अर्थशब्देन सुखं दुःखहानञ्च विवक्षितम्। सामर्थ्यशब्दस्य व्युत्पत्तिः एवं भवति। सङ्गतः अर्थः अनया इति समर्था। तस्याः भावः सामर्थ्यम् इति। अत्र शङ्का भवितुमर्हति। प्रवृत्तिः व्यापारः, फलं तु पुरुषगतम्। अतः कथम् अस्याः प्रवृत्तेः फलसम्बन्धः भवितुमर्हति? प्रवृत्तेः अर्थवत्वं फलसम्बन्धः इत्युक्तं किल। फलसम्बन्धः पुरुषस्यैव भवति, प्रवृत्तिस्तु व्यापारः। अतः कथं प्रवृत्तेः फलसम्बन्धः इति शङ्कायाम् उच्यते। समीहमानः तम् अर्थम् अभीप्सन् जिहासन् वा तम् अर्थम् आप्नोति जहाति वा। अर्थस्तु सुखं सुखहेतुः दुःखं
दुःखहेतुश्च सत्यं फलं पुरुषगतमेव अत्र तु प्रवृत्तेः उच्यमानः फलसम्बन्धः पुरुषद्वारक एव विवक्षितः पुरुषद्वारा फलसम्बन्धः प्रवृत्तेः भवति न तु साक्षात् इति विवक्षितम् एवं सर्वं व्याख्याय अर्थवत् इत्यत्र अर्थशब्दं व्याख्याति भाष्यकारः अर्थस्तु सुखं सुखहेतुः दुःखं दुःखहेतुश्च इति अर्थप्रतिपत्तिः इत्यत्र यः अर्थशब्दः अस्ति सोऽपि अनेन व्याख्यातः तत्रापि अर्थशब्दस्य सुखं सुखहेतुः दुःखं दुःखहेतुश्च अर्थः अर्यते गम्यते इति व्युत्पत्त्या अर्थशब्दः अयं ज्ञेयमात्रवाची यद्यपि उपेक्ष्यं वस्तु अपि अर्थशब्देन उच्यते तथापि तत्र प्रवृत्तिः न भवति अतः प्रकृते उपयोगाभावात् अर्थशब्दः प्रकृते संकुचितवृत्तिः भवति इति भाष्यस्य अभिप्रायः केचन एवं व्याख्यान्ति अर्थ्यते उपादेयतया हेयतया वा अपेक्ष्यते इति अर्थः इति अत्र वीतरागस्य दुःखं शरीरादिकं प्रमेयं भवति दुःखहेतुः कः इति चेत् प्रवृत्तयः दोषाश्च इति अत्र ज्ञातव्यम् अत्र सुखं सुखहेतुः दुःखं दुःखहेतुश्च इति किमर्थम् उक्तम् अयमयं सुखहेतुः अयमयं दुःखहेतुः इति विशिष्य कुतो नोच्यते इति चेत् तत्र आह भाष्यकारः सोऽयं प्रमाणार्थः अपरिसङ्ख्येयः प्राणभृद्भेदस्य अपरिसङ्ख्येयत्वात् इति सोऽयं सः अयं सः प्रमाणगम्यत्वेन प्रथमवाक्ये उक्तः प्रमाणतः अर्थप्रतिपत्तौ प्रवृत्तिसामर्थ्यात् अर्थवत् प्रमाणमिति किल प्रथमं वाक्यं तत्र प्रमाणगम्यत्वेन यः अर्थः उक्तः सः अयम् अर्थस्तु इति वाक्ये निरुक्तः सोऽयं प्रमाणार्थः प्रमाणसम्बन्धी अर्थः अपरिसङ्ख्येयः भवति अयं सुखहेतुरेव अयं दुःखहेतुरेव इति विशिष्य निश्चेतुम् अशक्यः इत्यर्थः अपरिसङ्ख्येयः इत्यस्य विशिष्य निश्चेतुम् अशक्यः इत्यर्थः ग्राह्यः अयं सुखहेतुरेव अयं दुःखहेतुरेव इति विशिष्य निश्चेतुम् अशक्यः कुतः इति अग्रे उच्यते अत्र अनियमः विवक्षितः अव्यवस्थितः इति अर्थः विवक्षितः प्रमाणसम्बन्धी अर्थः सोऽयं प्रमाणार्थः अव्यवस्थितः अनियतः भवति कुतः इति चेत् प्राणभृद्भेदस्य नानाप्राणिनाम् अपरिसङ्ख्येयत्वात् अनियतस्वभावत्वात् एकमेव वस्तु कञ्चित् प्रति सुखं जनयति कञ्चित् प्रति दुःखं जनयति अतः एकमेव वस्तु अनियतस्वभावं भवति परिव्राट् कामुक शुनाम् एकस्यामेव योषिति कुणपः कामिनी भक्ष्यम् इति तिस्रो विकल्पनाः इति एका उक्तिः सन्यासिनः न एकस्यामेव योषिति सन्यासिनः कुणपबुद्धिः भवति अयं कुणपः इति बुद्धिः भवति कामुकस्य कामिनी इति बुद्धिः भवति शुनस्तु इदं भक्ष्यम् इति बुद्धिः भवति अतः एकस्यामेव योषिति तिस्रः विकल्पनाः जीवभेदेन भवन्ति एवम् अन्यापि उक्तिः भवति तदेव प्रीतये भूत्वा पुनर्दुःखाय जायते तदेव कोपाय यतः प्रसादाय च जायते इति एकमेव वस्तु कदाचित् प्रीतिं जनयति कदाचित् दुःखं जनयति कदाचित् कोपं जनयति कदाचित् प्रसादं जनयति न केवलं भिन्नभिन्नपुरुषान् प्रति एकमेव वस्तु भिन्नभिन्नस्वभावं भवति किन्तु एकं पुरुषं प्रत्यपि एकमेव वस्तु कालभेदेन
कालभेदेन सुखं वा दुःखं वा जनयति। यथा पुष्टिदमपि क्षीरं पित्तोपहतं प्रति तिक्तं भवति। अतः क्षीरम् एकं पुरुषं प्रति पुष्टिप्रदं, पुरुषान्तरं प्रति रोगविवर्धकम्। अतः वस्तूनाम् अनियतस्वभावत्वात् इदं वस्तु सुखहेतुरेव, इदं वस्तु दुःखहेतुरेव इति विशिष्य निश्चेतुम् अशक्यत्वात् सामान्यतः सुखं सुखहेतुः, दुःखं दुःखहेतुः इत्येव भाष्यकृता अभिहितं, न तु विशिष्य। एवं प्रमाणस्य अर्थवत्वम् उपपाद्य आक्षेप्त्र यः प्रमेयापलापः कृतः एवं तत्त्वज्ञानात् इति सूत्रावगतज्ञानस्य प्रमितित्वापलापोऽपि कृतः। तत्परिहाराय सर्वस्यापि अर्थवत्वम् इदानीं भाष्यकारः दर्शयति। अर्थवति च प्रमाणे प्रमाता प्रमेयं प्रमितिः इति अर्थवन्ति भवन्ति। कस्मात् अन्यतमापाये अर्थस्य अनुपपत्तेः इति। सर्वमपि अर्थवत् भवति। प्रमाता अर्थवान् भवति, प्रमेयम् अर्थवत् भवति, प्रमितिरपि अर्थवती भवति। कथम् इति चेत् प्रमाणशब्दस्य प्रमाकरणम् अर्थः। प्रमा च सकर्मकक्रिया भवति, विषयसाकाङ्क्षा क्रिया। एवञ्च विषयः एव प्रमायाः कर्म भवति। अतः प्रमाविषयः सिद्धो भवति, प्रमेयं सिद्धं भवति। करणञ्च कर्तुः आक्षेपकं भवति। करणं हि सकर्तृकम्, अतः कर्तारं विना करणं न भवति। अतः करणं कर्तारम् आक्षिपति इति प्रमा कर्तापि सिद्ध्यति प्रमाता। अतः प्रमाणस्य अङ्गीकारेण प्रमातापि सिद्ध्यति, प्रमेयमपि सिद्ध्यति, प्रमितिरपि सिद्ध्यति इति। तत्र अन्यतमापाये प्रमेयाद्यपलापे प्रमाणस्य अर्थवत्व अनुपपत्तेः सर्वस्य अर्थवत्वं सिद्धम् इति। अत्र यद्यपि प्रमातुः प्रमेयस्य प्रमितेः प्रमाणस्य च अर्थवत्वम् उक्तं, तथापि अर्थवत्वं भिन्नं भिन्नं भवति। प्रमातुः अर्थवत्वं किं रूपम् इति चेत् प्रमित्यधीनप्रवृत्त्या प्रमितिविषय अर्थसम्बन्धित्वम् एव प्रमातुः अर्थवत्वम्। प्रमाता प्रमित्या प्रवर्तते। इदं रजतम् इति प्रमित्या रजते प्रवर्तते पुरुषः। प्रवृत्तस्य तस्य पुरुषस्य प्रमितिविषयेण अर्थेन रजतेन यः सम्बन्धः स एव प्रमातुः अर्थवत्वं, रजतवत्वं, रजतसम्बन्धित्वं, रजतलाभः, रजतसम्बन्धित्वमेव प्रमातुः अर्थवत्वम्। एवञ्च प्रमितिविषय अर्थसम्बन्धित्वं प्रमातृनिष्ठम् अर्थवत्वम्। अत्र अयमपि विवेकः ज्ञेयः। अर्थः यदि उपादेयः तर्हि उपादानद्वारकम् अर्थवत्वं भवति। यदि सः अर्थः हेयः तर्हि हानद्वारकम् अर्थवत्वम्। यदा वस्तुतः सुखहेतुः अर्थः भवति, किन्तु दुःखहेतुत्वेन कश्चित् पुरुषः तम् अर्थं गृह्णाति, तस्य पुरुषस्य सुखहेतौ दुःखहेतुत्वभ्रमः जातः। ततश्च सः तस्य हाने प्रवर्तते। तदा तु सुखहेतु अर्थहानवत्वमेव आत्मनः भवति। प्रमातुः किमस्ति? अर्थसम्बन्धित्वं नास्ति। सुखहेतुभूतः यः अर्थः तद्धानवत्वमेव भवति। अतः वास्तवम् अर्थवत्वं तदानीं पुरुषस्य न भवति। यदि वस्तुतः दुःखहेतुः कश्चित् अर्थः तस्य हानमेव सिद्ध्यति, तर्हि प्रमाणमपि वस्तुतः दुःखहेतुसम्बन्ध्येव भवति इति विवेकः। प्रमेयगतम् अर्थवत्वं कीदृशम् इति चिन्तनीयम्। अतः अर्थः नाम प्रमेय एव, स्वस्य स्ववत्वं तु न युज्यते। अतः प्रमेयस्य अर्थवत्वं न सुवचम् इति यद्यपि भाति, तथापि अत्र अर्थशब्दः अर्थयाथात्म्यपरः, तत्त्वपरः।
तत्त्वं नाम अर्थयाथात्म्यं प्रमेयस्य अर्थवत्वं यदा व्यवह्रियते तदा अर्थशब्देन अर्थयाथात्म्यं विवक्षितं तत्त्वं विवक्षितं तथा च प्रमेयं प्रमाणगृहीतप्रकारशाली भवति इति कथितं भवति प्रमेयम् अर्थयाथात्म्यवत् इति उच्यते तस्य कोऽर्थः प्रमेयं प्रमाणेन गृहीतः यः प्रकारः तच्छाली भवति इत्यर्थः रजतस्य अर्थवत्वं कदा यदि इन्द्रियेण प्रमाणेन रजतत्वरूपः प्रकारः गृहीतः इदं रजतम् इति ज्ञानविषयीभूतः प्रकारः रजतत्वं तद्वत्वं रजते भवति चेत् रजतस्य अर्थवत्वमस्ति इति उच्यते रजताख्यं प्रमेयम् अर्थवत् इति अतः प्रमाणगृहीतप्रकारशाली भवति इत्यर्थः प्रमेयम् अर्थवत् इत्यस्य प्रमितेः अर्थवत्वं किं रूपम् इति चेत् अर्थ अव्यभिचारित्वमेव तद्वति तत्प्रकारकत्वम् एव प्रमितेः अर्थवत्वं तथा च कस्यापि अपलापः कर्तुं न शक्यते इति भाष्यस्य आशयः भाष्यगतम् आद्यं वाक्यं प्रकारान्तरेण अवतारितं प्रमाणादीनां मध्ये प्रथमतः निर्दिष्टं प्रमाणं तस्य प्राधान्यप्रदर्शनार्थम् इदं भाष्यवाक्यम् इति उक्तं तदा अर्थवति च इत्यादि भाष्यवाक्यस्य वार्तिकोक्तरीत्या अर्थवर्णनं कर्तव्यं भवति कथमिति चेत् प्रमात्रादीनाम् अर्थवत्वं प्रमाण अर्थवत्वाधीनं भवति प्रमाणस्य अर्थवत्वे एव प्रमात्रादीनाम् अर्थवत्वं भवति प्रमातुः प्रमेयस्य प्रमितेश्च अर्थवत्वं भवति अन्यतमशब्दः भाष्ये विद्यमानः प्रकरणवशात् प्रमाणमात्रपरः च प्रमाणापाये कस्यापि अर्थः नोपपद्यते इति पङ्क्त्यर्थः वर्णनीयः अत्र तु काचित् शङ्का भवितुमर्हति प्रमाणस्य अर्थवत्वं नाम अर्थाव्यभिचारि प्रमितिजनकत्वं तथा च प्रमितेः अर्थवत्वं ज्ञायते चेदेव प्रमाणस्य अर्थवत्वं ज्ञातुं शक्यते अतः प्रमाणप्राधान्यं कथं प्रमाणस्य अर्थवत्वे ज्ञाते एव प्रमितेः अर्थवत्वं ज्ञातुं शक्यते इति कथनं कथं युज्यते इति शङ्का तत्र समाधानम् एवं विवक्षितमस्ति सत्यं लोके एवमेव भवति प्रमितेः अर्थवत्वं ज्ञायते चेदेव प्रमाणस्य अर्थवत्वं ज्ञातुं शक्यते किन्तु वेदे अदृष्टार्थबोधकवाक्यानां प्रामाण्यं कथं ज्ञायते आप्तप्रणीतत्वेन हेतुना ज्ञायते आप्तः अत्र ईश्वरः विवक्षितः आप्तप्रणीतत्वादिना हेतुना अदृष्टार्थबोधकवाक्यानां प्रामाण्यम् अनुमाय तदनन्तरमेव प्रमात्रादि त्रयस्य अर्थवत्वम् अवधार्यते इति अभिप्रायेण एवमुक्तम् उक्तचतुर्वर्गे प्रमाता यदि उपेक्षकरूपः स्यात् तर्हि प्रकृत उपयोगः नास्ति प्रकृत अनुपयोगात् प्रवृत्तिपर्यन्तवन्तं पुरुषमेव प्रमातृत्वेन भाष्यकारः आह यस्य इत्यारभ्य यस्य ईप्सा जिहासा प्रयुक्तस्य प्रवृत्तिः सः प्रमाता सः येन अर्थं प्रमिणोति तत् प्रमाणं यः अर्थः प्रतीयते तत् प्रमेयं यत् अर्थविज्ञानं सा प्रमितिः इति तत्रत्याः पङ्क्तयः एवञ्च ईप्सा जिहासा प्रेरितस्य यस्य पुरुषस्य प्रवृत्तिः भवति सः प्रमाता इति उच्यते प्रमाणं नाम किं येन करणेन सः प्रमाता अर्थं प्रमिणोति तत् प्रमाणं प्रमाकरणं प्रमाणं यः अर्थः तेन प्रतीयते तत् प्रमेयं प्रमाविषयः प्रमेयं यत् अर्थविज्ञानम् अर्थविषयिणी या प्रतीतिः सा प्रमितिः इति उच्यते चतसृषु च एवं विधासु
अर्थतत्त्वं परिसमाप्यते इति अग्रिमं वाक्यम्। अर्थतत्त्वं परिसमाप्यते इत्यस्य वार्तिके एवम् अर्थः उक्तः। अर्थतत्त्वस्य हानोपादानरूप विनियोग योग्यता अथवा उपेक्ष्यता भवति इति। अर्थतत्त्वं परिसमाप्यते इति वाक्यस्य अयमर्थः। अर्थतत्त्वस्य हानोपादानरूप विनियोगयोग्यता वा उपेक्ष्यता वा भवति इति। तदा इदं वाक्यं चतुर्वर्गस्य अर्थवत्वं यत् प्रमितं तन्निगमनरूपम् इति अवगन्तव्यम्। अथवा तस्य वाक्यस्य अन्यथा प्रवृत्तिः अपि दर्शयितुं शक्यते। प्रमाणानाम् अर्थवत्वम् उक्तं किल, प्रमाणादिचतुर्वर्गस्य अर्थवत्वात् अपलापः कर्तुं न शक्यते इति सिद्धं। तथापि संशयादीनां सूत्रोक्तानां कथम् अनपलप्यत्वं सिद्ध्यति इति शङ्कायाम् इदं वाक्यं प्रवृत्तं। चतसृषु च इति वाक्यम्। अस्मिन् व्याख्याने परिसमाप्यते इत्यत्र परिसमाप्तिः नाम व्याप्यत्वं तथा च अर्थतत्त्वम् उक्तविधाचतुष्टय अन्यतमव्याप्यम् इत्यर्थः। अत्र विधाशब्दोऽपि अस्ति, तत्त्वपदमपि अस्ति। विधाशब्दः धर्मपरः, तत्त्वपदं धर्मपरम् इत्यभिप्रेत्य एवम् उक्तम्। यत्र यत्र अर्थतत्त्वम् अस्ति तत्र उक्तविधा प्रमात्रादि उक्तविधाचतुष्टय अन्यतमं भवति। इत्युक्ते प्रमातृत्वादि प्रकारचतुष्टय अन्यतमं भवति इति। अतः अर्थतत्त्वं प्रमात्रादिषु भवति। तत्र सर्वत्र प्रमातृत्वाद्यन्यतमः धर्मः भवति इति वाक्यार्थः। परन्तु विधाशब्दः तत्त्वपदञ्च यदि धर्मिपर्यन्तम् इति उच्यते तर्हि एवम् अर्थः वर्णनीयः भवति। सर्वोऽपि अर्थः उक्तप्रमात्रादि चतुर्वर्गान्तर्गतः इति। अर्थतत्त्वं चतसृषु परिसमाप्यते इति वाक्यस्य एवम् अर्थः प्रमात्रादि सर्वोऽपि अर्थः उक्तप्रमात्रादि चतुर्वर्गान्तर्भूतः इति। तथा च संशयादेः सूत्रोक्तस्य अनन्यत्वात् तत्र पृथक् अर्थवत्वं न उपपादनीयम् इति अभिप्रायः। इतः परं सर्वमपि मुक्तचतुर्वर्गान्तर्गतमेव इति दर्शयितुं प्रश्नं करोति, किं पुनः तत्त्वम् इति। सूत्रोक्तं संशयादिकमेव न, अनुक्तं यत्किञ्चिद्वा भवतु सर्वमपि चतुर्वर्गान्तर्गतमेव इति दर्शयितुम् अस्य प्रश्नस्य इदानीम् अवतारः। किं पुनः तत्त्वं? सतश्च सद्भावः, असतश्च असद्भावः। सत् सत् इति गृह्यमाणं यथाभूतम् अविपरीतं तत्त्वं भवति। असच्च असदिति गृह्यमाणं यथाभूतम् अविपरीतं तत्त्वं भवति इति। तच्छब्दः प्रकृतपरामर्शी भवति। यत्पदोत्तरं तत्त्वशब्दस्य प्रयोगः भवति तत्पदार्थं तत् इति पदेन गृहीत्वा त्वप्रत्ययेन तदसाधारणधर्मः वक्तव्यः इति अभिप्रायेण भाष्यकारः आह सतश्च सद्भावः असतश्च असद्भावः इति। शुक्तितत्त्वं नाम किम् इति चेत् शुक्तिपदोत्तरं तत्त्वशब्दः प्रयुज्यते। अतः तत्पदेन शुक्तिं गृहीत्वा त्वप्रत्ययेन तदसाधारणधर्मः वक्तव्यः। अतः शुक्तितत्त्वं नाम शुक्तित्वं। शुक्तेः असाधारणधर्मः शुक्तित्वं। तदेव च शुक्तितत्त्वं। रजततत्त्वं नाम रजतत्वम्। एवं सतश्च सद्भावः असतश्च असद्भावः इति। एवं धर्मवाची तत्त्वशब्दः धर्मविशिष्टधर्मिपरतयापि प्रयुज्यते इति बोधयितुं भाष्यकारः आह सत् सदिति गृह्यमाणं यथाभूतम् अविपरीतं तत्त्वं भवति इत्यादि। अत्र सतश्च सद्भावः
तत्त्वं भावस्य भावत्वं तत्त्वम् असच्छब्देन अभावः विवक्षितः अभावस्य तत्त्वम् अभावतत्त्वं नाम अभावत्वमेव असतश्च असद्भावः सत् सदिति गृह्यमाणं यथाभूतम् अविपरीतं तत्त्वं भवति पूर्वं तु तत्त्वपदस्य धर्मपरत्वम् अभिप्रेत्य अर्थः वर्णितः इदानीं तत्त्वपदस्य धर्मिपरत्वमपि अस्ति इति दर्शयति यथाभूतम् इत्यस्य गृहीतप्रकारेण वर्तमानम् इत्यर्थः अविपरीतम् इत्यस्य तत्प्रकारविरोध्याकाररहितम् इत्यर्थः रजतं गृहीतप्रकारेण वर्तमानं सत् भवति सत् सदिति गृह्यमाणं यथाभूतम् अविपरीतं तत्त्वं भवति यथाभूतम् इत्यस्य अर्थः गृहीतप्रकारेण वर्तमानम् इदं रजतम् इति ग्रहणम् अस्ति चेत् गृहीतप्रकारः रजतत्वं तेन प्रकारेण यदि वर्तते तत्प्रकारविशिष्टं यदि भवति रजतत्वविशिष्टं यदि भवति तर्हि तत् यथाभूतम् इति उच्यते शुक्तिः इदं यत्र शुक्तौ इदं रजतम् इति भ्रमः जायते तत्र गृहीतप्रकारेण वर्तमाना न भवति शुक्तिः गृहीतप्रकारः रजतत्वं रजतत्वेन वर्तमाना न भवति शुक्तिः न हि शुक्तिः रजतत्वविशिष्टा अतः यत्र वस्तुतः रजतमस्ति तत्र इदं रजतमिति ज्ञानं जायते तत्र गृहीतप्रकारेण रजतत्वेन रजतं वर्तते अतः तत् रजतं यथाभूतम् अविपरीतं तत्प्रकारविरोध्याकाररहितम् एतत् किमर्थम् उक्तम् इति चेत् रजतत्वज्ञानं प्रति रजतत्वाभावः यथा विरोधी भवति तथा शुक्तित्वमपि गृह्यमाणं विरोधी भवति इति सूचनार्थमेव उक्तम् यतः नेदं रजतम् इति ज्ञानकाले इदं रजतम् इति ज्ञानं न जायते तद्वत् इयं शुक्तिः इति ज्ञानकालेपि इदं रजतमिति ज्ञानं न जायते अतः रजतत्वाभावः यथा रजतत्वस्य विरोधी आकारः तथा शुक्तित्वमपि रजतत्वविरोध्याकार एव इति सूचितं भवति इति एकं व्याख्यानम् अथवा यत्र कालभेदेन विरोधिधर्मः प्रादुर्भवति यथा पूर्वं घटः नीलः आसीत् पश्चात् पाकवशात् रक्तत्वम् आगतं तत्र विरोधिधर्मस्य अनुत्पत्तिपर्यन्तमेव नीलतत्वव्यवहारः भवति रक्तरूपस्य अनुत्पत्तिपर्यन्तमेव अथवा रक्तोत्पत्तेः प्रागेव इदं नीलतत्वम् इति व्यवहारः प्रामाणिकानां भवति अतः तत्र तु यथाभूतमेव वस्तु अस्ति यदि यथाभूतं गृह्यमाणं सदिति गृह्यमाणं यथाभूतं वस्तु सत् इति उच्यते तर्हि रक्तोत्पत्तेः परमपि इदं नीलतत्वम् इति व्यवहारापत्तिः कुतः गृहीतप्रकारेण तत्र घटः वर्तते गृहीतप्रकारः इत्युक्ते नीलः नीलरूपमेव गृहीतप्रकारः नीलरूपवत्वं नीलरूपवत्वे प्राक् अयं नीलः इति ग्रहणं जातं गृहीतप्रकारः नीलरूपवत्वं नीलरूपवत्ववान् भवति अयं घटः यः घटः नीलरूपवान् आसीत् स एव किल अधुनापि वर्तते तस्मात् इदं वस्तु यथाभूतमस्ति अतः इदं नीलम् अथवा इदं नीलतत्वम् इति व्यवहारापत्तिः तद्वारणाय उच्यते यथाभूतत्वमात्रं न पर्याप्तम् अविपरीतत्वमपि अपेक्षितम् इति यद्वस्तु तत्र भवति तत् गृहीतप्रकारेण वर्तमानं चेदपि तत्प्रकारविरोध्याकाररहितं न गृहीतप्रकारः नीलरूपवत्वं तद्विरोध्याकारः रक्तरूपवत्वं तद्रहितं न यतः इदानीं स एव घटः रक्तरूपवान् भवति अतः
सः घटः अविपरीतो न भवति। गृहीतप्रकारेण वर्तमानत्वात् यद्यपि तत्र वस्तु यथाभूतं तथापि अविपरीतं न भवति। तस्मात् तत्र नीलतत्त्वव्यवहारः प्रामाणिकानां न भवति इति दर्शयितुमेव अविपरीतम् इति प्रयुक्तम्। इदानीं शङ्का भवति, एवं सदसतोः उक्तचतुर्वर्गान्तर्भाववादिना तत्र प्रमेयान्तर्भावः एव असतः वक्तव्यः, किन्तु असतः प्रमेयान्तर्भावः अनुपपन्नः। कुतः? सत्वं नाम किम्, असत्वं नाम किम्? सत्वं नाम प्रमाणविषयत्वम्, असत्वं नाम तदभावः, प्रमाणविषयत्वाभावः। प्रमाण अविषयस्य प्रमाणविषयत्वं नैव घटते विरोधात्। अतः प्रमेये असतः अन्तर्भावः नैव भवितुमर्हति। तथा च सदसतोः उक्तचतुर्वर्गान्तर्भावः कथं सम्भवति इति शङ्का। किञ्च असत् इति उक्तं किल, असद् इति किम् उच्यते? निरूपाख्यमेव उच्यते, शशशृङ्गादिकं तुच्छमेव उच्यते असदिति। अत्यन्त असति प्रमाणसम्बन्धः नैव उपपादयितुं शक्यते इत्यपि शङ्का भवति। अतः पृच्छति, कथम् उत्तरस्य प्रमाणेन उपलब्धिः इति। इतः प्राक् असच्च असदिति गृह्यमाणं यथाभूतम् अविपरीतं तत्त्वं भवति इति। इदं वाक्यम् अभावपरम्। कथम् उत्तरस्य प्रमाणेन उपलब्धिः इति इदानीं पृच्छति। तत्र समाधानं वदति, सति उपलभ्यमाने, सत्यपि उपलभ्यमाने तदनुपलब्धेः प्रदीपवत् यथा दर्शकेन दीपेन दृश्ये गृह्यमाणे तदिव यत् न गृह्यते तत् नास्ति। यदि अभविष्यत् इदमिव व्यज्ञास्यत विज्ञानाभावात् नास्ति इति। एवं प्रमाणेन सति गृह्यमाणे तदिव यत् न गृह्यते तत् नास्ति। यदि अभविष्यत् इदमिव व्यज्ञास्यत विज्ञानाभावात् नास्ति इति। तदेवं सतः प्रकाशकं प्रमाणम् असदपि प्रकाशयति इति भाष्यग्रन्थः। तस्य अयम् अभिप्रायः। तदनुपलब्धेः इति वर्तते किल, तेन अनुपलभ्यमानत्वमेव उच्यते, प्रमाणविषयत्वं तु न उच्यते इति शङ्कायां दृष्टान्तमाह प्रदीपवत् इति। सत्यपि उपलभ्यमाने तदनुपलब्धेः, उपलभ्यमानं वस्तु यद्यपि अस्ति तथापि तदनुपलब्धेः प्रदीपवत् इति। उपलब्धियोग्यं वस्तु न उपलभ्यते इति। कथं प्रदीपः शशशृङ्गग्राही भवितुमर्हति इति चेत् तदेव तत्र शङ्कायाम् इदानीं विव्रियते भाष्यकारेण। यथा दर्शकेन दीपेन दृश्ये गृह्यमाणे तदिव यत् न गृह्यते तत् नास्ति इति। दीपः स्वसम्बद्धं सर्वं वस्तु प्रकाशयति, दर्शनयोग्यं सर्वं दीपः प्रकाशयति। अतः दृश्यं सर्वं घटादिकं गृह्यते। दीपे सत्यपि यत् घटादिकम् इव न गृह्यते तत् नास्ति। दीपे सति घटः गृह्यते किन्तु पटः न गृह्यते। तर्हि दर्शनयोग्यः पटः यतः न गृह्यते ततः सः तत्र नास्ति इति निर्णीयते। यदि अभविष्यत् इदमिव व्यज्ञास्यत, यदि पटः अपि अत्र अभविष्यत् तर्हि इदमिव घटादिकमिव पटोपि ज्ञातः स्यात्, किन्तु न ज्ञायते। विज्ञानाभावात्, पटोपलब्धेः अभावात् पटः नास्ति इति निर्धार्यते। एवं प्रमाणेन सति गृह्यमाणे तदिव यत् न गृह्यते। एवञ्च एवमेव प्रमाणेन किञ्चित् प्रमेयं यदा गृह्यते तदा अन्यत् यत् न गृह्यते तत् नास्ति इति निश्चीयते। यदि तदपि अभविष्यत् तर्हि इदमिव तदपि ज्ञातं स्यात्, यतः न ज्ञायते अतः नास्ति इति। अत्र तत् नास्ति इति वचनात् असच्छब्दः
अत्यंत असत्परः न किंतु अभावपरः तस्य च प्रमाणगम्यत्वम् उपपद्यते इति दर्शितं भवति। तदुपरि शंका भवति दीपस्य प्रमाणस्य वा भावग्राहिणः अभावग्राहित्वं कथम् उभयोरपि ग्रहणं यदि अङ्गीक्रियते तर्हि इदं घट तदभाववत् इति उभयवत्ता बुद्धिः स्यात् इति शंका भवति। तत्र अस्यां शंकायाम् एव अयं ग्रन्थः अवतीर्णः दृश्ये गृह्यमाणे तदिव यत् न गृह्यते इति। अयम् अभिप्रायः पदार्थः द्विविधः भवति। अत्र अभावशब्दः प्रयुक्तः किल न भावः अभावः भावभिन्नः इत्यर्थः। तथा च पदार्थः द्विविधः भाव तद्भिन्नभेदात्। अत्र भिन्नपदेन यथा यथम् अभावचतुष्टयस्य ग्रहणं विवक्षितं तथा च यः भावः यदा गृह्यते तदभावः एव तदा गृह्यते इति अस्माभिः न उच्यते, किन्तु अन्यस्य अभावः गृह्यते। अतः एकस्यैव एकत्र एकदा भावाभावग्राहित्वम् उपपन्नम् इति। तन्नास्ति इति भाष्यस्य तस्य अभावः इत्यर्थः। यदि दीपेन यदा दीपेन रूपं गृह्यते तदा रसः न गृह्यते, तावता रसाभावः कथं सिद्ध्यति इति चेत् तत्र उच्यते यदि इत्यारभ्य भाष्यकारेण उच्यते यदि अभविष्यत् इदमिव व्यज्ञास्यत विज्ञानाभावात् नास्ति इति। अयमभिप्रायः केवलम् अग्रहणमेव अभावसाधकम् इति न मन्तव्यं, किन्तु योग्यानुपलब्धिरेव इति। आदौ भाष्ये दृष्टान्ते अर्थम् उपपाद्य दाष्टान्तिके प्रमाणे एक भाव अन्य अभावग्राहित्वम् उपपादितम्। अतएव एवम् इत्यारभ्य वाक्यद्वयं दृश्यते भाष्ये। यदि इत्यारभ्य वाक्यद्वयं दृश्यते। यदि अभविष्यति इदमिव व्यज्ञास्यते विज्ञानाभावात् नास्ति इति पर्यन्तं दृष्टान्ते अर्थस्य उपपादनम्। एवं प्रमाणेन सति गृह्यमाणे तदिव यत् न गृह्यते तत् नास्ति। यदि अभविष्यति इदमिव व्यज्ञास्यते विज्ञानाभावात् नास्ति इति दाष्टान्तिके प्रमाणे एकभावग्राहित्वम् अन्य अभावग्राहित्वञ्च उपपाद्यते। एतावता घटे दीपेन दृश्यमाने दीपदृश्य पट अनुपलब्ध्या पटाभावग्रहणम्। एवं चक्षुरादि प्रमाणगम्यः यः घटादिः तस्य अनुपलब्ध्या घटाद्यभावस्य ग्रहणम् इति सिद्धं भवति। एवञ्च अनुपलब्धिरूपं यत् अभावग्राहकम् अतिरिक्तं प्रमाणम् इति तु भ्रमः न कर्तव्यः। अतः अग्रे दृष्टान्तस्य अभिप्रायं स्पष्टयति भाष्यकारः तदेवं सतः प्रकाशकं प्रमाणम् असदपि प्रकाशयति। सद्ग्राहकम् इन्द्रियमेव असतः अपि ग्राहकम् अभावे प्रमाणम् इन्द्रियमेव अनुपलब्धिः सहकारिणी। तदेवम् इत्यत्र एवम् इत्यस्य दीपवत् इत्यर्थः। नीलादि रूपाभाव प्रत्यक्षे दीपापेक्षा दृश्यते। दीपस्य च चक्षुः सहकारित्वात् चक्षुरपि अभाव प्रत्यक्षे अपेक्षितम् इति। भाव प्रत्यक्षे इन्द्रियं चक्षुरादिकं करणतया क्लुप्तं तदेव अभाव प्रत्यक्षेपि करणम् इति सिद्ध्यति। अनुपलब्धिः तर्हि न करणं किन्तु सहकारिकारणम् इति अभिप्रायः। एवञ्च भावाभावयोः द्वयोरपि प्रमेये अन्तर्भावः निरूपितः।